देवी दुर्गा सप्तशति प्रथमोऽध्यायः मधुकैटभवधो नाम प्रथमोऽध्यायः अस्य श्रीप्रथमचरित्रस्य ब्रह्माऋषिः महाकाळीदेवता गायत्रीछन्दः नन्दाशक्तिः रक्तदन्तिकाबीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपम् श्री महाकाली प्रीत्यर्दे प्रथम चरित्र जपे विनियोग ध्यान खड्गम चक्र गदे शुचाप परिघा शूलम भुषुंडी शि शंखम संदी करस्त्रिनयना सर्वांग भूषावृता नीलाश्मीर्ति मददशका सेवे महाकालिका यामस्तौस्वीते हरौ कमलजो हंतु मधुम कैटभम ಓಂ ನಮಶ್ಚಂಡಿ ಓಂ ಐಂ ಮಾರ್ಕಂಡೇಯ ಉಚ ಸಾವರ್ಣಿ ಸೂರ್ಯತನಯೋ ಯೋಮನು ಕಥ್ಯತೆಷ್ಟ ನಿಶಾಮಯ ವಿಸ್ತರಾದ್ಗದತೋ ತದುತ್ಪತ್ತಿರಗದ ಮಮ್ಮ ಮಹಾಮಯುಭಾವೇನ ಯಥಮನ್ವಂತರಾಧಿ ಸ ಬೂವ ಮಹಾಭಾ ಸಾವರ್ಿಷ್ಟನಯೋ ರವೆ ಸ್ವಾಚಿಷೇಂತರೆ ಪೂರ್ವ ಚೈತ್ರವಂಶಸುಭವ ಸುರಥೋ ನಮ ರಾಜತೆ ಕ್ಷಿತಿಮ ಪಾಲಯತ ಸಮ್ಯಕ್ ಪ್ರಜಾ ಪುತ್ರಸನ್ ಬೂವು ಶತ್ರುವೋ ಭೂಪ ಕೋಲಾಧ್ವಂಸಿ ಸೈರಭವದ್ಯು ಮತಿಪ್ರಬಲದಂಡಿ ನೂನೈರ ಪಿ ಸ ತೈರ್ಯುದೆ ಕೋಲಾಧ್ವಂಸಿರ್ಜಿ ತತ ಸ್ವುರ ಮಾಯತೋ ನಿಜ ದೇಶ आक्रांत स महाभागस्त प्रबलिभि दुर्बलस्य दुर्बल दुरात्म कोशो बल चापृतम तपुरे तत त मृगया व्याजन हृतस्वाम्य स भूपति एकाकी आह्य जगाम गहनम वनम सतत्राश्रमद्राक्षीजवर्यधस प्रशान्त श्वापदा कीर्ण मुनि शिष्योपशोभितं तस्त्वा च मुनिना तेन सकृतः इतश्चे तश्च विचरमस्तस्मिन् मुनिवराश्रमे सोचिन्तयत् तदा तत्र ममत्वा कृष्ट चेतना मत्पूर्वै पालितं पूर्वं मयहीनं पुरं हीतत मग्रृत्यैस्तैर सदृत्तैः न जाने स प्रधानो मे हस्ती सदा मदः मम वैरिवशं यातः कान्भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम् असम्यग्व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययं सञ्चितः सुतिदुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततम् चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श सः स पृष्टस्तेन कस्त्वं भूहेतुश्च गमनेत्र गमनेऽत्र कः सशोक इव कस्मात्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्य वचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच स तं वैश्यप्रश्रयावनतो नृपम् वैश्य उच सर्नाम वैश्योहुत्त्पन्नों धनीकूले पुत्रदारेरस्त धनलोभाद साधु विहीनच्चारे इर पुत्रैरादा मेधनम वनम्यागत दुखी निरस्तबंधु सोहम नेदी पुत्राण कुशलाकुशलात्मिकाम् वृक्तिम स्वजनानां च चात्र छात्रसंस्थितः किम् नु तेषां गृहे क्षेममक्षेमं किन्नु सामप्रतम खतम ते किन्नु सदृत्ता दुर्वृत्ता किन्नु मेसुता राजोवाचा यैरनिरस्तो भवाम लुब्दय पुत्रदार आदि वीरदनै तेषु किम् भवतः स्नेह मानसम् वैश्य उवाचा एवमेतद्यथा प्राहा भवानस्मग्गतं वचः किं करोमि न बज्ञति मम निष्टुरता मनः आइ संत्यज्य पितृस्नेहं धनलुब्धैर निराकृतः पति स्वजनहार्दं च हारदितेश्वेव मे मनः किमे तन्ना बीजा नामि जानन्नपि महामते यत् प्रेम प्रवणं चित्तं विगुणेश्वपि बन्धुशः तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्नमनस्तेष्वप्रीतिषु निष्ठुरम् मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तु तौ यथा यथार्हं तेन संविदम् उपबिष्टौ कथा काशिच्चक्र दुर्वैश्यपाथिवराजोवाच भगवस्तामह प्रशुम्छा्येक वदस्व तत्त दुखा ये मनस स्वचित्ता जानतोपि यथाज्ञस्य जानत ये किमेतन्मुन सतम अयम च निकृत पुत्रैर्दारैर्भृत्यैस्तथोज्झित स्वजनेन च संत्यक्त स्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिवाच ज्ञानमस्ति समय जनो ऋषयगोचरे विषयाच महाभागया चंप पृथक पृथक् दिवांधा प्राणि केक्चिरात्र बंधास्तरे कचिदिवा तथा रात्रु प्राणिस्तु्यदृष्ट ज्ञानो मनुजा सत्यम किं तो नहि कव यतो हि ज्ञानिनः सर्वे पशुपक्षिं मृगादयः ज्ञानं च तन्मनुष्यणां यत्तेषां मृगपक्षिणां मनुष्यणां च यत्तेषां तुल्यमन्यत् ततोभयोः ज्ञानेपि सति पश्यैतां पतगां च अवचञ्चुषु कणमोक्षाद्रुतां मोहत् पीड्यमानान् अपिक्शुधा पी मानुषा मनुजव्याघ्र साविलाशा सुतां प्रति लोभाक प्रत्युपकाराया कि न तथा मम ममतावर्ते मोहगर्ते निपति महामाया प्रभावेन संसारस्थिकारिणा तन्नात्र विस्मय कार्यो योग निद्रा जगत महा तया महामेंचा तै समूत जगत् चेतांसि देवी भगवती बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्य विश्व जगदेतराचरम सैषा प्रसन्ना वरदान नृना सा विद्या पर मुक्तिर्हेतुभूता सनातनी संसारबंधे सर्वेश्वरेश्वरी राजोवाचा का ही सा महामे यां भवान्

देवासिध्यथ मिर्भवती यदा उत्पन्नेति तदा लोके साथ्यभिधीये योग निद्रा यदा विष्णुर्जगते अभजत कल्पान्ते भगवान प्रभु तदा द्वावसुर घोरौ विख्यात मधुकटभौ विष्णुकर्णमलोत हंत ब्रह्मत स कमले विष्णु स्थितो ब्रह्मा प्रजापति दृष्ट्वा तसुर चौग्रौ प्रसुक्त चनार्दनम तुष्टावयोग निद्राताग्रहृदय स्थित विबोधनार्थय हरेर् हरिनेकृतालं विश्वरीगद्दात्रत्रीं स्थित संहारकारिणी निद्रा भगवतीं विष्णरतुलां तेजस प्रभु ब्रह्मोवाच त्वं स्वाहा त्वं स्वदा त्वं हि वषट्कारः स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्यविशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयाई तत पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टौ सृष्टि रूपात्वं स्थिति रूपा, रूपा च पालने तथा समृत्ति रूपान्ते जगतोस्य जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रत्रिर्मोहरात्रिश्च दारुणा वस्वीरीबोधलक्षण लज्जा तुष्टिस्त्वं शांति शांति शातिषातिर खड्गिनी शूलिनी घोरा गदिनी चक्रिनी तथा शंखिनी चापिनी बाणाबु बाणाबूशुंडी पिघायुध सौम्या सौम्यतराशेष सौम्येभ्यस्वती सुंदरी परापराणाम परमा त्वमेव परमेश्वरी यच्च किंचित् क्वचिद् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्ति सा त्वं किं स्तूयसे मया यया त्वया जगत् स्रष्टा जगत् पातात्ति यो जगत् निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णु शरीरग्रहण महमीशान एव च कारितास्ते यतो तस्त्वं कहस तो तुम शक्तिमान भवेत् सा त्वमित्थं प्रभावै स्वैरुदारैर्देवी संस्तुता मोहयैतौ दुरादर्शावसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नियतामचिता लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णु प्रबोधनार्दा निहंत मधुकैटभ नासिका रस निर्गम्य दर्शने तस्थ ब्रह्मणों व्यक्तजन्मन उतस्थ जगन्नाथ स्तया मुक्त जनादन एन वेशयना च तौ मधुकैटभौ दुरात्मानावतिवीर्यपराक्रमौ क्रोधरक्तेक्षणावत्तुं ब्रह्मणां जनितोद्यमौ समुक्ताय ततस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामायाविमोहितौ उक्तवन्तौ वरोस्मत्तौ व्रियतामिति केशवम् श्रीभगवानुवाच भवेतामद्य मे तुष्ट मम वध्यावु भावपि किमनेन वरेनात्र एतावृद्धि वृतम मम ऋषिरुवाच वंचिताभ्यामिति तदा सर्वमापोमयम् जगत् विलोक्य ताभ्याम् गदितो भगवान् कमलेक्षण आवाम जही यत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेतुक्ता भगवता शंखचक्रगदावृता चक्रेन वैच्छिने जघने शिवसी तय एमेशा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभाव से भूय शृणु वदा ते ऐं जय जय श्री स्वस्ति श्री पुराणे सावर्णिके सवर्णिम देवी महात्म्ये मधुकैटभवधो नाम प्रद्याय आहुति ओम एं साय सायुधाई सशक्तिका सपरिवार सवाहनाय ऐं बीजाधीष्ठाई महाकाय महाआहुति समर्पयामी नमः स्वाहा इति देवी महात्म्ये मधुकैटभवधो नाम प्रद्मोऽध्यायः सम्पूर्णम्